व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य एतस्य पादस्य चितः तिसृभ्यो जसः चतुरः शशि एतेषां सूत्राणां व्याख्यानं जायमानं विद्यते। एतद्विषये पूर्वं वयं काशिकाग्रन्थं पश्यामः। काशिकाकारः किं विचारयति एतद्विषये। चितः इति सूत्रविषये काशिकाकारः कथयति चितः अन्तः उदात्तः भवति। चितः इत्यनेन केवलं चकारितसंज्ञकस्य प्रत्ययस्य ग्रहणं न भवति, अपि च चित् प्रत्ययान्त समुदायः अत्र गृह्यते। तेन चित् प्रत्ययान्तः यः प्रकृति प्रत्यय विशिष्टः समुदायः स एव अत्र चित्पदेन गृह्यते, तस्य अन्तः उदात्तः भवति। यथा अत्र भञ्जभास मिदो घुरच् इति सूत्रं वर्तते। अत्र भञ्जधातोः यदा घुरच् इति प्रत्ययः भवति, घुरुच् इत्यत्र उर इति अवशिष्यते, अन्यस्य सर्वस्य तत्र अनुबन्धत्वात् लोपः भवति। अत्र भञ्जघटकः यः जकारः तस्य कुत्वेन गकारे सति अत्र यः अनुस्वारः सः तावत् तत्र परसवर्णे सति अकारः भवति इति कृत्वा भङ्गूर इति भवति। स्वादिकारे कृते सति भङ्गुरम्। एवम् अत्र भासधातोः भासुरं, मिदधातोः अत्र मिदेर्गुणः इति गुणे सति मेदुरम् इति रूपं जायते। अत्र भङ्गुरं भासुरं मेदुरम् इति प्रकृतिप्रत्ययः समुदायः यः भङ्गुरं भासुरं मेदुरम् इत्यादि रूपः वर्तते, तस्य अन्तः उदात्तः भवति। तेन सर्वत्र र घटकः अकारः उदात्तः भवति। एवम् एतस्य स्वरूपम्। आगस्त्यकौण्डिन्ययोरगस्त्यकुण्डिनच कुण्डिनः। अत्र अगस्त्यकौण्डिन्ययोः अगस्त्यकुण्डन अगस्त्य शब्दस्य स्थाने कौण्डिन्य शब्दस्य स्थाने अगस्ति इति कुण्डिनच् इति आदेशः भवति। अत्र कुण्डिनच् इति यः आदेशः कौण्डिन्यस्थाने भवति सः चित् वर्तते। अतः चित् प्रत्ययान्तः अत्र कुण्डिन इति भवति। तस्य अन्त्यः नकारघटकः अकारः स उदात्तः भवति। अतएव अत्र काशिकाकारोऽपि वदति चिति प्रत्यये प्रकृतिप्रत्ययसमुदायस्य अन्तः उदात्तः इष्यते। तेन बहुपटवः उच्चकैः। किमर्थम् एतदुच्यते? यथा तत्र बहुपटवः इत्यत्र अत्र बहुच प्रत्ययः पटु शब्दात् वर्तते। अतः अत्र अन्तः यदा प्रकृतिप्रत्ययसमुदायः अन्तः उदात्तः भवति इति कथनेन बहुपटु इत्यत्र टु घटकः उकारः उदात्तः भवति। उच्चकै इत्यत्र अकच् प्रत्ययः वर्तते, स च टेः प्राग् भवति इति कृत्वा अत्र कै घटकः ऐकारः उदात्तः भवति। अनुदात्तौ सुप्पितौ इति रीत्या अत्र पटवः इत्यत्र व घटकः अकारः अत्र उदात्तः न भवति, अनुदात्तः भवति। अत्र अनुदात्तौ सुप् इति सूत्रेण तत्र शशः अनुदात्तस्य सत्वात् इति एवं रूपेण अत्र विचारः जायते। अग्रे तावत् भाष्यकारः एतद्विषये किं विचारयति तावद् वयं विचारयामः।
चितः इति सूत्रविषये अत्र प्रदीपकारः कथयति अन्तः इति वर्तते, अर्थात् अन्तःशब्दस्य अत्रापि अनुवृत्तिर्भवति। अन्तःशब्दस्य अनुवृत्तेः सत्त्वात् अत्र अन्तः एव उदात्तः भवति। अत्र यः अन्तःशब्दः कस्मात् आगतः इति तत्र विचारे तु कर्षात् ततो घयोन्त उदात्तः इत्यस्मात् सूत्रात् अन्तःशब्दः अत्र सर्वत्र तत्र अनुवर्तते एतेषु सर्वेषु सूत्रेषु। अस्तु तावत्। अत्र घुरच् इति आदेः प्रत्ययस्य कुण्डिनच् इति आदेः अप्रत्याच्यः ग्रहणम्। तो घुरच् इति आदेः प्रत्ययस्य आदेः प्राप्तः आसीत् उदात्तः। कुण्डिनच् इत्यत्रापि अत्र अप्रत्ययः वर्तते, तथापि आदेः प्राप्तः आसीत्। तत्सर्वं प्रबाध्य अनेन चितः इति सूत्रेण अन्त्यः उदात्तः भवति। चितः सप्रकृतकेर्बह्वकजर्थम्, यथा अस्माभिः पूर्वमुक्तमासीत्, चित् इत्यनेन प्रकृतिप्रत्ययसमुदायस्य ग्रहणं भवति। किमर्थं? येन यत्र बहुच प्रत्ययः वर्तते तत्र बहुच प्रत्ययस्यापि अन्तः उदात्तः स्यात्। एतदर्थं तत्र सप्रकृतिकस्य ग्रहणं भवति। किं प्रयोजनं? बहुवकजर्थम्, अर्थात् बहुच प्रत्ययार्थम् अकच प्रत्ययार्थं। अतएव तस्य व्याख्यानमपि विधाति भाष्यकारः बहुजर्थम् अकजर्थं च। बहुजर्थं तावत् बहुभुक्तं बहुकृतं, तत्र बहुच प्रत्ययः भुक्तशब्दात्। अकच प्रत्ययः सर्वकैः विश्वकैः उच्चकैः नीचकैः सर्वके विश्वके इत्यादौ। तत्र सर्वे एते शब्दाः अन्तोदात्तः भवन्ति। अत्र बहुच प्रत्ययः यत्र वर्तते, अकच प्रत्ययः यत्र वर्तते, तस्य अन्तोदात्तता प्राप्ता आसीत्। तत्प्रबाध्य अनेन चितः सप्रकृतेः ग्रहणात् अत्र अन्तः उदात्तः भवति सर्वस्य समुदायस्य। प्रश्नः भवति चितः सप्रकृतेर्बहुकजर्थम् इति यद् वार्तिकं वार्तिककृता उपन्यस्तं, तद् वार्तिकं किं विधेयस्वरूपेण नियमस्वरूपेण वा स्वीकरणीयम् इति प्रश्नः उदेति। भाष्यकारः कथयति एतस्य कथनस्य आवश्यकता नास्ति न वक्तव्यं। मतुपलोपः अत्र द्रष्टव्यः। चितः अत्र मतुपलोपः वर्तते। चित् अस्ति अस्मिन्, चकारः इति संज्ञकः यस्मिन्, एवं भूतः समुदायः चित् इति अत्र एतस्वरूपं भवति। मतुपलोपः अत्र द्रष्टव्यः। तद् यथा पुष्पका येषां ते पुष्पकाः, कालका येषां ते कालकाः, अथवा अकारो मत्वर्थीयः, अत्र अकारः मत्वर्थीयः भवति। अत्र एवं वदति अत्र यत् सर्वकाः विश्वकाः उच्चकैः नीचकैः सर्वके विश्वके, अत्र मतुप्रत्ययः अत्र वर्तते। मतुवर्थः का प्रत्ययः, यथा अर्थात् ठन् प्रत्ययः भवति अतिरिठनौ इति सूत्रेण, तेन तथा भवितुमर्हति। तो पुष्पका येषां ते पुष्पकाः, कालका येषां ते कालका, अथवा अकारः प्रत्यर्थीयः वर्तते। तुन्दः घाटः इति वदति। पूर्वसूत्रनिर्देशः स चित्तवान् चितः इति। एतस्य किं तात्पर्यम्? अत्र कैयटः एतद्विषये विचारयति। चिद अवयवत्वात् समुदायः चित् उच्यते। चितः अवयवत्वात् समुदायः चित् भवति, तेन तत्र तस्य अन्तः उदात्तः भवति। अग्रे कथयति लक्ष्यानुरोधात् गौणोप्यर्थः क्वचित् आश्रयते। गौणोप्यर्थः अर्थात् यः चित् नास्ति, चित् अचित् समुदायः तत्रापि गौणः। केवलं चित् प्रत्ययः स तत्र मुख्येन चित् वर्तते। चितचित् घटित समुदायः प्रकृति प्रत्यय समुदायः सः गौड़ः चित् वर्तते। तो लक्ष्यानुरोधात् क्वचित् गौड़स्य ग्रहणं
क्वचित मुख्यस्य ग्रहणम इति तात्पर्यम्। लक्षानुरोधात् गौड़ोप्यर्थः क्वचित आश्रियते। अकचः चित्तम् अस्यैव अर्थस्य लिंगं, लिंगं नाम हेतुः तत्र तद्विषये वर्तते। अन्यथा एकाच्त्वात् अकचः चित्तं न स्यात्। अन्यथा अत्र एकाच्त्वात् अत्र अकचः चित्तं न कुर्यात्। कृतं तेन ज्ञायते तथा भवति। अथवा अकारः मत्वर्थीय इत्यस्य अथवा इत्यस्य किं तात्पर्यम्? अत्रापि कैयटः कहते थे मुख्यः एव शब्दार्थः एवम् आश्रितः भवति। मुख्यः एव शब्दार्थः, यः शब्दार्थः उच्यते स एव तत्र आश्रितः भवति। न नयं चित्तस्य इति भाव्यम्, अर्थात् चित्तस्य इति करणीयम् आसीत्। किमर्थम् अत्र कृतं वर्तते? उच्यते पूर्वसूत्र निर्देशः, निर्देशश्च पूर्वसूत्रे निर्देश चित्तवान् चित्तवान् चितः, चित् अस्ति अस्य इति चित्तवान्, चित्तवान् इत्यर्थे चितः इति वर्तते। तो चितः इत्यत्र अकारः मत्वर्थीयः वर्तते। चित् अस्ति अस्मिन् एवं भूतः समुदायः चित् भवति। तो तेन पूर्वसूत्र निर्देशश्च चित्तवान् चित इति, चित्तवान् यः च चितः एवं तत्र कर्तते। तो इत्थम् आदाय अत्र बहुव्रीहि चितः इति सूत्रे अत्र बहुव्रीहि समासम् अनाश्रित्य केवलम् अत्र मत्वर्थीय प्रत्ययः चकारः इति यस्य इति चित्, चित् इत्यनेन केवलं प्रत्ययः गृह्यते। किन्तु चित् चकारित संज्ञकः अस्ति अस्मिन् यस्मिन् समुदाये स समुदायः चित् भवति। तादृशः चित् भवति अत्र प्रकृतिप्रत्यय समुदायः। तेनैव तस्य ग्रहणं स्यात्। पृथक्तया अत्र ससमुदायस्य चितः ग्रहणम् इति प्रकृतिप्रत्यय समुदायस्य चितः इत्यनेन ग्रहणम् इति कथनस्य आवश्यकता नास्ति। एवं अत्र समाहितम्। तो एवं रीत्या अत्र चितः इति यत् पदं वर्तते तत् पूर्वव्याकरणे प्रथमया कार्ये निर्दिश्यते। तेन चित्वात् समुदायः चित्तवान् यः समुदायः तस्य अन्तः उदात्तः भवति इति तस्य अर्थः प्रतिपद्यते। कुण्डिराजादयोऽपि विदेशवद्भावेन चित्तवन्तः उच्यन्ते, अतः तेभिः अन्तोदात्तः भवन्ति इति तात्पर्यं वर्तते। अच्छ नागेश भट्टः अत्र चिदवयवत्वात् इति प्रतीकमादाय अत्र किञ्चित् वदति। अत्र चिदवयवत्वात् इति यत् कथनं वर्तते नागेशभट्टस्य तद्विषये कहते एवं च गम्यमानार्थत्वात् अप्रयोग एव लोपः। गम्यमानार्थत्वात् अप्रयोगः एव तस्य लोपः भवति। सौत्रः मतुपलोपः इत्याशयम् अन्ये। सौत्रत्वात् अत्र मतुपलोपः भवति इत्यपि आशयः भवति। तो एवं एतस्य सूत्रस्य व्याख्यानम् अत्र सम्पद्यते। अग्रे सूत्रं वर्तते तिसृभ्यो जसः। तिसृभ्यो जसः इति सूत्रविषये अत्र कथयति तावत् काशिकाकारः सः कथयति यत् तिसृशब्दात् विहितः यः जस् तस्य अन्तः उदात्तः भवति, समुदायस्य अन्तः उदात्तः भवति। यथा अत्र तिसृशब्दात् यदा जस् प्रत्ययः तिसृ जस् भवति, जकारस्य संज्ञां जातं तिसि अस् इति भवति, यणि सति तिस्रः इति भवति। तो त्रिसि इति शब्दात् अत्र उत्तरं यत् जस् सः जस् एव उदात्तः भवति। वस्तुतः जस् इति अनुदात्तौ सुपितौ इति सूत्रेण अनुदात्तः वर्तते, किन्तु तस्य स्थाने तिसृभ्यो जसः इति सूत्रेण उदात्तविधानं भवति इति कृत्वा तिस्रः तिष्ठन्ति। यत्र स्रघटकः कारः उदात्तः, अन्य सर्वम् अनुदात्तं भवति इति।
अत्र उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य इत्यस्य अपवादः। उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य इति रीत्या अत्र स्वरितः स्यात् तिस्र घटकः स्र घटकः अकारः, यतो हि तिस्रि घटकः तत्र ऋकारः यः वर्तते सः उदात्तः वर्तते। तस्य स्थाने यदा यड् भवति तस्मात् परः जस् घटकः जस् इत्यस्य अस् इति यः अकारः सः अनुदात्तनुदात्तो सुप्पितो इति सूत्रेण तेनुदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य इति सूत्रेण सः स्वरितः स्यात्, स्वरितः न भवेत् उदात्तः भवेत्। एतदर्थम् एतत् सूत्रं वर्तते। शसि उदात्त यणो हल पूर्वाति सिद्धे अन्यत्र बहुवचने षट् चतुर्भ्यो हलादि इति विधानात् जसेव लभ्यते इति जस ग्रहणम् उपसमस्तार्थम् एके इच्छन्ति अति तिस्रौ इत्यत्र स्वरो मा भूत्। अत्र षट् चतुर्भ्यो हलादि इति विधानात् जसेव लभ्यते। अत्र जस ग्रहणं किमर्थं वर्तते? उपसमस्तार्थम् उपसमस्तार्थं भवति एतदर्थम् एवं केचन तत्र इच्छन्ति। तेन अतिस्रौ इत्यत्र तादृशस्य स्वरस्य विधानं न भवति इत्यर्थः। एवं अत्र विचारः सञ्जातः। एतद् विषये अत्र चतुराशशि इति सूत्रस्य क्षमतां तिसृभ्यो जसः इति सूत्रव्याख्यानावसरे तावत् पूर्वं भाष्यग्रन्थात् पूर्वमेव कैयटः किञ्चित् भूमिकारूपेण वदति। सः कथयति अर्थगतं बहुत्वं शब्दे आरोप्य बहुवचननिर्देशः तिसृभ्यः इति वर्तते। ये तिसृभ्यः इति निर्देशस्य का आवश्यकता वर्तते? तिसृशब्दस्तु एक एव। तर्हि शब्दज्ञानात् अत्र यद्यपि तिसृशब्दः बहुवचनान्तः तेन त्रिसिभ्यो जसा इत्यपि वक्तुं शक्यते, किन्तु त्रिशब्दः त्रिसङ्ख्याबोधकः नास्ति, अपि तु शब्दबोधकः वर्तते। अतः अत्र एकवचनमेव करणीयमासीत्। बहुवचनस्य निर्देशः कथं? तदा उच्यते तिसृशब्दस्य यः बहुत्व अर्थः वर्तते, तो अर्थगतं बहुत्वं शब्दे आरोप्य बहुवचन निर्देशः तिसृभ्यो जस इति वर्तते। अनुदात्तस्य त्रिशब्दे स्थाने अत्र त्रिशब्दः, अन्तोदात्तस्य त्रिशब्दस्य स्थाने यः तिसृशब्दः आदेशः भवति, सः स्थाने यद्वा सोऽपि अन्तोदात्तः भवति। ततः परस्य जसः अनुदात्तत्वापवादः अत्र उदात्तत्वं विधीयते। उदात्तेणो हलपूर्वात् इत्यत्र असर्वनामस्थान ग्रहणानुवर्तनात् जसः उदात्तत्वं न प्राप्नोति, अतः अत्र त्रिसिभ्यो जसः इति सूत्रं कथितम्। तो एवं रूपेण एतस्य पूर्वपीठिका अत्र दर्शिता कैयटेन। अत्र भाष्यकारः किं विचारयति? भाष्यकारः कथयति जस इति किमर्थम्? अत्र जस प्रत्ययस्य अत्र कथनस्य का आवश्यकता वर्तते? तदा उच्यते तिसृका अर्थात् स्वार्थिक अनुप्रत्ययः भवति। तिसृभावे संज्ञायां कन्योपसंख्यान् इति तिस्रादेशः भवति। अत्र स्वार्थिकानां प्राकृतलिङ्गसंख्या तिवर्तनात् एकवचनान्तत्वम् अत्र वर्तते। बहुवचनान्तम् एव इदं भाष्ये इति रीत्या अत्र तादृशम् अत्र प्रश्नः अत्र सञ्जातः। एतद्विषये पुनः वार्तिककारः कथयति तिसृभ्यो जसग्रहणानर्थक्यम् अन्यत्राभावात्। तिसृभ्यः अत्र जसग्रहणस्य आवश्यकता नास्ति। किं कारणम्? अन्यत्र अभावात्, अन्यत्र तादृशं ग्रहणं न वर्तते। न हि अन्यत्र अन्यत् तिसृशब्दः शब्दात् अन्तोदात्तत्वं प्रयोजयति। अन्यत्र तु जसः अर्थात् जसः विहाय कुत्रापि तिसृशब्दस्य अन्तः उदात्तत्व विधानं न केनापि सूत्रेण भवति। अत्र प्रश्नः भवति किं कारणं तथा उक्तं वर्तते? उच्यते बहुवचन विषये तिसृशब्दः, बहुवचन विषये तिसृशब्दस्य प्रयोगः भवति। तेन एकवचन द्विवचने तस्य प्रयोगो एव नास्तः। अस्मात् हेतोः एतादृशं कथनं। तदा उच्यते शशि भवितव्यं, शशि तत्र तादृशं स्वरूपं स्यात्। तदा उच्यते उदात्त यणो हल पूर्वात् इति इत्यनेन सूत्रेण तत्र स्यात्, अतः तत्र ग्रहणं न कृतं वर्तते। अन्याः सर्वाः हलादयः विभक्तयः, अन्याः
अर्थात भीस भ्यास एते तत्र हलादयः विभक्तयः सन्ति। अतः तत्र तादृशस्य स्वरूपस्य स्थितिः नास्ति। तत्र षट् त्रिचतुर्भ्यो हलादिः झल्युपोत्तमम् इत्यनेन अत्र स्वरस्य विधानं भवितुमर्हति। अतः जसं विना ग्रहणं जसः एव ग्रहणं स्वतः भविष्यति, जस ग्रहणस्य अत्र आवश्यकता नास्ति इति तात्पर्येण अत्र जस इति किमर्थं भगवता भाष्यकारेण उपस्थापितम्। अत्र उदाहृतं तेन च इदानीम एव उदाहृतं तिसृका। तिसृका तिस् शब्दात् तत् कन् प्रत्ययः स्वार्थिका कन् प्रत्ययः भवति। तो नित स्वरः अत्र बाधकः भविष्यति। नित्यादिनित्यं सूत्रेण आद्युदात्तता स्यात्। सा आद्युदात्तता न भवेत् एतदर्थम् इति सूत्रं वर्तते। स यथैव अनुदात्तो सुपितो इत्येतं स्वरं बाधते एवं नित स्वरमपि बाधेत् एतदर्थम् अत्र जस् ग्रहणं कृतं वर्तते। तदा उच्यते अयं दोषः नास्ति, नैष दोषः। कथं? येन न प्राप्ते तस्य बाधनं भवति, न च अप्राप्ते अनुदात्तो सुपितौ इत्येतस्मिन् तीसरी स्वर आरभ्यते नित्स्वरे पुनः प्राप्ते च प्राप्ते च। अर्थात अत्र येन न प्राप्ते यो विधिरारभ्यते स तस्य बाधकः भवति इति परिभाषया अत्र अप्राप्ते अनुदात्तो सुपिते तस्मिन् तीसरी स्वरः आरभ्यते। अर्थात अत्र अप्राप्ते अनुदात्तो सुपितो इत्येतस्मिन् न तीसरी स्वरः अत्र आरभ्यते। अतः तस्य बाधकः कथं स्यात्? तर्हि कस्य अवश्य प्राप्तो नित् स्वर अत्र एतस्य तत्र आरम्भः भवति? उच्यते नित् स्वरे। अर्थात् तदा कन् स्यात्? नित्यादिनित्यमिति सूत्रेण अत्र प्राप्ते च प्राप्ते नित् स्वरस्य स्थितिः भवति। तदा तस्य अपवादार्थम् एतत् सूत्रम् अत्र उक्तं वर्तते। अर्थात् एतस्मिन् सूत्रे जस् इति कथनं वर्तते। अथवा मध्ये बाधाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इत्येवं तीसरी स्वरः अनुदातो सुपितौ इति स्वरं बाधिष्यते, नित् स्वरं न बाधिष्यते। तत्र अपरापि परिभाषा वर्तते। मध्ये अपादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्, उत्तरान् विधीन् बाधन्ते पूर्वान् विधीन् बाधन्ते। पूर्व विधि अत्र कः वर्तते? तो पूर्व विधि अत्र यः वर्तते सः अनुदातो सुपितौ इत्येव वर्तते। अतः तस्य बाधकः तु भविष्यति, किन्तु नित्यादिनित्यं तस्य बाधकः न भविष्यति। तदर्थम् अत्र जस् ग्रहणं कृतं वर्तते इति तात्पर्यम्। अथवा इति विषये अत्र कैयटः कथयति पूर्वविज्ञातबाध्यविषये प्रवृत्त्या चरितार्थविधिं विप्रतिषेधात् परः विधिर्बाधते। अर्थात पूर्व विज्ञात बाध्य विषय प्रवृत्त्या चरितार्थम विधिं विप्रतिषेधात् परः विधिः बाधते। अत्र परः विधि तस्य बाधकः भविष्यति। पुनः अत्र जस् ग्रहणस्य प्रयोजनं वक्ति। अत्र भाष्यकारः उपसमस्तार्थम एके जसः ग्रहणम् इच्छन्ति। उपसमस्तार्थम अर्थात समास विषय, यथा अतितिस्रौ अतितिस्रः। अत्र तिस्रः अतिक्रान्तः इति अतितिस्रः, तिस्रः अतिक्रान्तौ अतितिस्रौ, तिस्रः अतिक्रान्ताः अतितिस्राः तिस्रः। एवं रूपेण अत्र वर्तते। एतदर्थम् अत्र जसः ग्रहणं कृतं वर्तते। कैयटः एतस्य व्याख्यानं ददाति। समासेऽपि तिसृ शब्दात् परः सुप् भवति इति। अर्थात् समासेऽपि तिसृ शब्दात् परः सुप् भवति, यथा अतितिस्रौ इत्यत्र। अतेः अकृत् पदे इत्यत्र अतेर् धातुलोपः इति वक्तव्यम्। अकृतेः अकृत् पदे अतेः धातुलोपः, अतेः अत्र धातुलोपः भवति इति वचनात् प्राप्तम् अन्तोदात्तं बाधित्वा विभक्तेः उदात्तत्वम् अत्र भवति। अत्र च उदात्त स्वरितोरिणः स्वरितोरुदात्तस्य इति सूत्रेण अत्र स्वर व्यवस्था भवति। तेन अतितिस्रा इत्यत्र तु इष्यते एव
जस उदात्त दशः उदात्तत्वम् इति उदाहरणेन भाष्यकृता एतस्य स्वरूपस्य तत्र उपस्थानं कृतवान्। तो इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र सम्पन्नं भवति। अग्रे तावत् सूत्रं वर्तते चतुरः शशि। चतुरः शशि इति सूत्रस्य विषये तावत् किं विचारयति पूर्वं तत्र काशिकाकारः इति तद्विषये पूर्वं वयं विचारयामः। चतुरः शशि परतः अन्तः उदात्तः भवति, अर्थात शशि विभक्तौ परे चतुर्शब्दस्य अन्तः उदात्तः भवति। चतुरः पश्य, अत्र शशि विभक्तिः वर्तते, तस्मिन् तस्यां विभक्तौ तत्र सत्याम् अत्र चतुर्शब्दात्, चतुर्शब्दस्य यः अन्तः, अन्तः का भवति तु घटकः उकारः, सः उदात्तः भवति। चतुरः पश्य इत्येव रूपेण एतस्य स्वरूपं वर्तते। चतस्रादेशे आदिदात् निपातनाद् यणादेशस्य च पूर्वविधौ स्थानिवत्वात् अयं स्वरः न भवति। अर्थात चतस्रादेशे यथा स्त्रीत्ववीक्षायां चतस्रादेशः भवति, चतुरो स्त्रियां तिसरी चतस्री इति सूत्रेण। तो चतस्रादेशे आद्युत्तनिपातनात् यणादेशस्य च पूर्वविधौ स्थानिवत्वात् अयं स्वरः न भवति। चतस्रः पश्य एवं रूपेण अत्र काशिकाकारः एतस्य विषये स्वीयं व्याख्यानं कृतवान्। भाष्यकारः किं विचारयति एतद् विषये वयं विचारयामः। भाष्यकारः कथयति शशि स्त्रियां प्रतिषेधो वक्तव्यः। शशि परे स्त्रियां अन्तोदात्तस्य प्रतिषेधः वक्तव्यः। चतस्रः पश्य एव रूपेण। यतो हि स्थानोद्भावेव अत्र उदात्तता स्यात्, पृथक्तया विधानस्य आवश्यकता नास्ति। चतुरः शशि स्त्रियाम् अप्रतिषेध आद्युदात्त निपातनात्। अत्र विचारेण कथयति, अत्र भाष्यकारः स कथयति चतुरः शशि स्त्रियाम् अप्रतिषेधः। स्त्रियां स्त्रीलिंगे विद्यमानः यः चतुर्शब्दः तत्र शशि परे तस्य अन्तः उदात्तः न भवति इति तात्पर्यम्। अप्रतिषेधः इत्यस्य किं तात्पर्यम्? अनर्थकः प्रतिषेधः इति अप्रतिषेधः, अर्थात तस्य सः प्रतिषेधः अनर्थकः भवति। प्रश्नः भवति तर्हि शशि स्वरः कस्मात् न भवति? स्वरः तत्र शशि स्वरः कस्मात् न भवति? तदा उच्यते आद्युदात्त निपातनात्। शशि इत्यत्र आद्युदात्तस्य निपातनं भवति। प्रश्नः जायते आद्युदात्तस्य निपातनं करिष्यते, स निपातन स्वरः शशि स्वरस्य अत्र बाधकः भविष्यति। कथम अत्र निपातनात् स्वर विधानं कर्तुं शक्यते इति प्रश्नः जागर्ति। तत्र उच्यते अत्र प्रदीपकारः अत्र उपस्थाप्यते स्थानोद्भावात् आद्युदात्तत्वे सिद्धे पुनः आद्युदात्त निपातनम् अन्यस्य स्वरस्य बाधकं भवति इति कृत्वा तादृशं विचारम् अत्र जायते। अग्रे तावत् अत्रैव कश्चन अन्यः अत्र विचारयति। एवमपि उपदेशिवद्भावो वक्तव्यः। उपदेशोद्भावो वक्तव्यः यदि उपदेशवत् तस्य स्वरूपं तिष्ठति, भिन्नं न भवति। यथैव हि निपातस्वरः भवति तथैव शशि स्वरं बाधते, एवं विभक्ति स्वरमपि बाधेत चतस्त्रीणामिति एतदर्थं तथा कृतं वर्तते। एवं अत्र विषये अग्रे अत्र वार्तिककारः कथयति यत् विभक्तिस्वर भावश्च हलादिग्रहणात्। विभक्तिस्वरस्य च भावः सिद्धः। अत्र कथं विभक्तिस्वरस्य भावः अत्र सिद्धः वर्तते? उच्यते हलादिग्रहणात्। हलाद् इत्यनेन ग्रहणात् तथा वक्तुं शक्यते। यदयं षट्त्रिचतुर्भ्यः हलादिः इति सूत्रे हलादिग्रहणं करोति तद् ज्ञापयति आचार्यः न निपातन स्वरो विभक्तिस्वरो बाधते। तो
एवं एतस्य व्याख्यानम् अत्र वर्तते। हलादिग्रहणात् यदयं षट् चतुर्भ्यो हलादि इति हलादिग्रहणं करोति तद्ज्ञाप्यति आचार्यः न निपातन स्वरः विभक्ति स्वरं बाधते। एवं अत्र विचारस्य जातः। अत्र विषये विचारणीयं यदस्ति कथम अत्र निपातन स्वरः विभक्ति स्वरं बाधते, किं वा निपातनम्, एतद्विषये वयं पुनः विचारयामः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।